अथ नरसिंहस्तुतिः ॐ उदयरविसहस्रद्योतितं रुक्षवीक्षम् प्रलयजलधिनादं कल्पकृद्वह्निवक्त्रम् सुरपतिरिपुवक्षश्छेदरक्तोक्षिताङ्गम् प्रणतभयहरं तं नारसिंहं नमामि प्रलयरविकरालाकाररुक्चक्रवाळं विरलय दुरुरोचिरोचिताशान्तराळ दहदह नरसिंहासह्यवीर्याहितं मे सरसरभसपादापातभाराभिरावप्रचकितचलसप्तद्वन्द्वलोकस्तुतस्त्वं रिपुरुधिरनिषेकेणेव शोणाङ्घ्रिशालिं दह दह नरसिंहासह्यवीर्याहितं मे तव घनघनघोषो घोरमाघ्राय जङ्घापरिघमलघुमुरुव्याजते जोगिरिं च घनविघटितमागाद्दैत्यजङ्घालसङ्घो दह नरसिंहासह्यवीर्याहितं मे कटकिकटकराजद्धाट्टगाग्र्यस्ताभा प्रकटपटतटित्ते सत्कटिस्थातिपट्वी कटुककटुकदुष्टाटोपदृष्टिप्रमुष्टो दह दह नरसिंहासह्यवीर्याहितं मे प्रखरनखरवज्रोत्खातरुक्षारिवक्षः शिखरिशिखररक्तैराक्तसन्देह देह सुवलिभशुभकुक्षे भद्रगम्भीरनाभे दह दह नरसिंहासह्यवीर्याहितं मे स्फुरयति तव साक्षात्सैव नक्षत्रमाला व्याप्तनक्षत्रमार्गम् अरिदरधरजान्वा दह दह नरसिंहासह्यवीर्याहितं मे कटुकविकटसटौघोद्घट्टनाद्भ्रष्टभूयो घनपटलविशालाकाशलब्धावकाशम् करपरिघविमर्दप्रोद्यमं ध्यायतस्ते दह दह नरसिंहासह्यवीर्याहितं मे हठलुठदलगिष्ठोत्कण्ठदष्टोष्ठ विद्युत्सठषठ कठिनोरःपीठभित्सुष्ठु निष्ठां पठति नु तव कण्ठाधिष्ठघोरान्त्रमाला दह दह नरसिंहासह्यवीर्याहितं मे हृतबहुमिहिराभासह्यसंहाररं हो हुतवह बहुहेति ह्रेपिकानन्तहेति अमितविहितमोऽहं संवहन् सैंहमास्यं दह दह नरसिंहासह्यवीर्याहितं मे गुरुगुरुगिरिराजत्कन्दरान्तर्गते वा दिनमणिमणिशृङ्गे वान्तवह्निप्रदीप्ते दधधतिकटुदंष्ट्रे भीषणोज्जिह्ववक्त्रे दह दह नरसिंहासह्यवीर्याहितं मे अधरितविबुधाब्धिध्यानधैर्यं विदीध्य द्विविध विबुधी श्रद्धा पितेन्द्रारिनाशम् विदधदति कटाहोद्घट्टनेद्धाट्टहासं दह दह नरसिंहासह्यवीर्याहितं मे त्रिभुवनतृणमात्र प्राणतृष्णन्तु नेत्रत्रयमतिलघितार्चिर्विष्टपाविष्टपादम् नवतररविताम्रं धारयन् रुक्षवीक्षम् दह दह नरसिंहासह्यवीर्याहितं मे भ्रमदभि ऋभुभयभेत्तर्भासि भो भो विभो भीः दह दह नरसिंहासह्यवीर्याहितं मे श्रवणखचितचञ्चत्कुण्डलोच्चण्डगण्ड भ्रुकुटिकटुललाटश्रेष्ठनासारुणोष्ठ वरद सुरदराजत्केसरोत्सारितारे दह दह दहदह नरसिंहासह्यवीर्याहितं मे प्रविकचकचराजद्रत्नकोटीरशालिन् दह सिञ्जिनीमुद्रिकावन् दहदह नरसिंहासह्यवीर्याहितं मे हरिदरमसिखेटौ बाणचापे गदां सन्मुसलमपि दधानः पाशवर्याङ्कुशौ च करयुगलधृतान्त्रस्रग्विभिन्नारिवक्षो दह दह नरसिंहासह्यवीर्याहितं मे चटचटचटदूरं मोहयभ्रामयारीं कडिकडिकडिकायं ज्वारय स्फोटयस्व जहि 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 वेगं शात्रवं सानुबन्धं दह दह नरसिंहासह्यवीर्याहितं मे विधिभवविभुदेशभ्रामकाग्निस्फुलिङ्गप्रसविकटदंष्ट्रोजिह्ववक्त्रत्रिनेत्र कलकलकलकामं पाहि मान्ते सुभक्तं दह दह नरसिंहासह्यवीर्याहितं मे कुरु कुरु करुणां तां साङ्कुरां दैत्यपोते दिश दिश विशदां मे शाश्वतीं देवदृष्टिम् जय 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 मूर्तेनार्तजेतौव्यपक्षं दह दह नरसिंहासह्यवीर्याहितं मे स्तुतिर्यमहितघ्नीसेविता नारसिंहीतनुरिव परिशान्ता मालिनीसाभितोलम् तदखिलगुरुमग्र्यश्रीदरूपालसद्भिः सुनियमनयकृत्यै सद्गणैर्नित्ययुक्ता सद्धितार्थानुसारी नरहरिनुतिमेतां शत्रुसंहारहेतुम् अकृतसकलपापध्वंसिनीं यः पठेत्तां व्रजति नृहरिलोकं कामलोभाद्यसक्तः इति श्रीनारायणपण्डिताचार्यविरचिता समाप्ता हरिः ॐ